ॐ ॐ पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरं संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरं संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरं हिन्दुधर्मं समाजं च पवित्रां संस्कृतिं तथा संरक्ष्य ननु कुर्याम विश्वं शान्तिसमन्वितम्। नमो नमः। मम नाम पल्लवी। अहं सियाटल संस्कृतकेन्द्रस्य कार्यकर्त्री अस्मि। अद्यतनविशेषकार्यक्रमे भवतां सर्वेषां हार्दं स्वागतं व्याहरामि। आदौ सियाटल संस्कृतकेन्द्रस्य कार्यकर्त्रीं नित्या भगिनीं तस्याः पुत्रीं शारदां च संस्कृतवैभवम् उद्दिश्य एकं गीतं गातुम् आह्वयामि। नमस्ते। पठत संस्कृतं वदत संस्कृतं लसतु संस्कृतं चिरं गृहे गृहे च पुनरपि पठत संस्कृतं वदत संस्कृतं लसतु संस्कृतं चिरं गृहे गृहे च पुनरपि ज्ञानवैभवं वेदवाङ्मयम् लसति यत्र भवभयापहारि मुनिभिरार्जितं कीर्तिराजिता यस्य प्रणयनात् व्यासभास कालिदास बाणमुख्य कविभिः व्यासभास कालिदास बाणमुख्य कविभिः पठत संस्कृतं वदत संस्कृतं लसतु संस्कृतं चिरं गृहे गृहे च पुनरपि स्थानमूर्जितं यस्य मन्वते वाग्विचिन्तका हि वाक्षु यस्य वीक्ष मधुरतां यद्विना जना नैव जानते भारतीय संस्कृतिं सनातनाभिधां वरां भारतीय संस्कृतिं सनातनाभिधां वरां पठत संस्कृतं वदत संस्कृतं लसतु संस्कृतं चिरं गृहे गृहे च पुनरपि जयतु संस्कृतं संस्कृतिस्तथा संस्कृतस्य संस्कृतेश्च प्रणयना च मनुकुलं जयतु संस्कृतं जयतु मनुकुलं जयतु जयतु संस्कृतं जयतु जयतु मनुकुलं जयतु जयतु संस्कृतं जयतु जयतु मनुकुलं पठत संस्कृतं वदत संस्कृतं लसतु संस्कृतं चिरं गृहे गृहे च पुनरपि पठत संस्कृतं वदत संस्कृतं लसतु संस्कृतं चिरं गृहे गृहे च पुनरपि लसतु संस्कृतं चिरं गृहे गृहे च पुनरपि गृहे गृहे च पुनरपि गृहे गृहे च पुनरपि। धन्यवादः नित्या भगिनी, धन्यवादः शारदे। अग्रे अद्यतनभाषणकार्यक्रमस्य वक्तुः परिचयं कारयितुं सान् रमोन् संस्कृतकेन्द्रस्य कार्यकर्तारं गुरुराज महोदयं निवेदयामि। नमस्ते। अद्य अस्माकं सौभाग्यं यत् सनातनवाङ्मये पर्यावरणसंरक्षण उल्लेखः इत्यस्मिन् विषये अस्मान् बोधयितुं श्रीमान् डॉक्टर कुप्पा विल्वेश शर्मवर्यः समागतः अस्ति। अयं महोदयः सम्प्रति वाराणस्यां सम्पूर्णानन्द संस्कृतविश्वविद्यालये प्राचीनव्याकरणविभागे उप अध्यापकत्वेन कार्यरतः अस्ति। व्याकरणे अद्वैतवेदान्ते च स्नातकोत्तरपदवीं व्याकरणे विद्यावारिधि पदवीं च प्राप्तवान् अस्ति अयं महोदयः। बहुभिः संस्थाभिः बहुषु विषयेषु सभाजितः अस्ति। अनेकेषु सदस्सु भाषणानि दत्तवान् च। शोधपत्राणां प्रकाशने प्राप्तकीर्तिः अस्ति एषः महोदयः।
एतेन लिखितं पुस्तकत्रयम् अपि सम्पादनाय प्रेषितम् अस्ति। विद्यावारिधिस्तरे 5 छात्राणां मार्गदर्शनं कुर्वन् अस्ति। स्वागतं महोदय। भवतः भाषणं श्रोतुकामाः वयं सर्वे अपि उत्कण्ठाः स्मः। श्रीगुरुभ्यो नमः। स्वतः पदपदांशादि विभागालङ्कृतिमञ्जुलां नानाविज्ञाननिलयां वन्दे संस्कृतवाक्कलाम्। प्रथमतः ये संस्कृतभाषाभिमानिनः तान् विशेषतः प्रणम्य ये च अस्य कार्यक्रमस्य निर्वाहकाः संयोजकाः तान् सर्वानपि संस्कृतेन मनसा अभिवन्द्य अस्मिन् अन्तर्जाले अथवा अनेन अन्तर्जालमाध्यमेन अहं किञ्चित् वक्तुकामोऽस्मि। मम विषयः वर्तते वेदेषु वेदेषु पुराणेषु च पर्यावरणदृष्टिः, वेदेषु वैज्ञानिकदृष्टिः, एवं संस्कृतभाषायाः माहात्म्यम् इत्येतान् अंशान् स्वीकृत्य यथासमयं यथामति अहम् अत्र भवतां पुरतः मदीयान् विचारान् उपस्थापयामि। अहं नाम्ना कुप्पा बिल्वेशशर्मा इति प्रस्तुते काले अहं काश्यां सम्पूर्णानन्दसंस्कृतविश्वविद्यालये व्याकरणविभागे कार्यरतोऽस्मि। यथा भवन्तः सर्वे संस्कृतानुरागिणः तथा भवत्सु अहमेकः अन्यतमः तथैव संस्कृतानुरागी। प्रथमं संस्कृतभाषायाः माहात्म्यविषये किञ्चिदहम् अत्र उपपादयामि। प्रायः अस्मिन् प्रपञ्चे अस्मिन् जगति 7,000 अधिकभाषाः विराजन्ते। तासु 7,000 भाषासु किमर्थं संस्कृतभाषायाः वैशिष्ट्यं? यद्यपि अद्यत्वे तस्याः प्रचारः, तया भाषया व्यवहारः कश्चन हीनः दृश्येत, तत्र किञ्चित् हीनता दृश्येत, तथापि महर्षयः, योग्याः, अद्यतनतपस्विनश्च सर्वे संस्कृतभाषायाः माहात्म्यम् आजगत् प्रसारयितुं प्रयतन्ते। भाषा नाम किं भवति? मदीयभावस्य आविष्कारकः कश्चन साधनविशेषः। सः साधनविशेषः यः कोऽपि भवतु, भावः मुख्यो वा तत्रत्य भाषा मुख्या वा इति पृष्टे नेत्रे पिधाय सर्वे बुद्धिमन्तः वदेयुः भाव एव मुख्यः, भावग्राही जनार्दनः इत्यपि अभियुक्तोक्तिर्वर्तते। एवं स्थिते संस्कृतभाषायाः किं माहात्म्यम्? रथः मुख्यो वा रथिकः मुख्यो वा इति पृष्टे रथः यः कोऽपि भवतु रथिक एव खलु मुख्यः। रथः इति गमनसाधनमात्रं, तत्र रथिकः एव मुख्यः। अतः 7,000 अधिकभाषासु अन्यतमां भाषाम् एकां स्वीकृत्य तत्र विशेषप्रतिपादने को हेतुः इति एका प्रथमा जिज्ञासा भवति। एवमेव भाषायाः
सौन्दर्यं संस्कृतभाषायाम् इतरापेक्षया अत्यधिकं सौन्दर्यं वर्तते इति पृष्टे इदमपि सर्वे जनाः नाङ्गीकुर्वन्ति। कुतः सर्वेषां जनानाम् अयं मनोगतः विषयो भवति। स्वस्वभाषा एव युक्ता इति तत्र दोषोऽपि नास्ति। सर्वेषां स्वकीयभाषासु आदरः सुतराम् अपेक्षते च। अतः इतरभाषापेक्षया प्राचीना भाषा इति कृत्वा योग्या इत्युक्तेऽपि तत्र तथा स्वारस्यं न भाति। यद्यत् प्राचीनं तद्योग्यम् इत्युक्तौ नवीनीकरणस्य निष्फलता स्यात्। अतः किं वैशिष्ट्यम् इतरभाषासु अविद्यमानम् अस्यामेव भाषायाम् उपलभ्यमानम् इति पृष्टे एकः विशेषः अवश्यं भाति। मया सौकर्यार्थं भवतां 4 अंशाः अत्र मया गण्यन्ते। 4 पैरामीटर्स् इति भाषा इत्यंशे अस्माकं पूर्वजैः महर्षिभिः महान् प्रयासः कृतः। केवलं पूर्वं मया उक्तरीत्या भाषा केवलं साधनमात्रं न। कुतः? यथा यद्यपि रथः मुख्यो वा रथिकः मुख्यो वा इति पृष्टे अवश्यं रथिकः मुख्यः, परन्तु कालोपि तत्र अद्य एरोस्पेस् मध्ये अत्यन्तं वेगेन कार्ये जायमाने अस्मिन् क्षणे अहं वृषभवाहनेनैव गच्छामि इति कश्चिन् मन्दः वदति चेत् तं यथा पश्यामः तथा अत्रापि भाषा साधनीभूते अपि पदार्थे मोडिफिकेशन् यावत् जातं तादृशमेव ग्राह्यम् इति लौकिकाः एव वदन्ति। अत एव इदानीं वृषभवाहनादिषु जनाः न गच्छन्ति। वेगेन यद् गच्छति विमानादिष्वेव गन्तुं जनाः इष्यन्ते। किमर्थं? तत्र अधिकसौकर्यं वर्तते। तादृशमेव यद्यपि संस्कृतभाषा प्राचीनायामपि तस्यां भाषायां प्रायः 7,000 इतरासु भाषासु अविद्यमानाः ये अंशाः इत्यस्य पैरामीटर्स् इति मया इत्यभिप्रायेण प्रयुज्यते। तत् संस्कृतभाषायां सुदृढम् उपलभ्यते। तत् किम् इत्युक्तौ विशेषतः इदं ध्यातव्यम्। अल्पैः शब्दैः अधिकस्य भावस्य आविष्करणम् इति। शब्दाः अल्पाः भवेयुः, तैः शब्दैः अभिप्रायाविष्करणं विरलं भवेत्, अधिकं भवेत्। विरलं नाम अधिकं भवेत्। यद्यपि इतरभाषासु एते अंशाः स्पृश्यन्ते, परन्तु संस्कृतभाषायां प्रतिपदम् इदम् आविर्भवति इति विशेषः। द्वितीयं, कदाचित् अस्माभिः प्रकटनावसरे कदाचित् अपार्थाः अपि दुष्टाः अर्थाः अपि ततः आविर्भूताः भवेयुः। तथा परन्तु इतरासु भाषासु तादृशक्लेशः अस्ति चेदपि संस्कृतभाषायाम् अपार्थस्य नाम दुष्टस्य अर्थस्य आविष्कारः तथा समीचीने शब्दे प्रयुक्तेपि दुष्टस्य अर्थस्य आविष्कारः इति संस्कृतभाषायां न्यूनम्। इतरभाषा परिशीलनापेक्षया। अतः अपार्थानाम् अवकाशो नास्ति इति सः तदेकं सौकर्यं। तृतीयं वर्तते नूतनशब्दनिर्माणशक्तिः। पाणिनिना भगवता महर्षिणा ये प्रायः 2000 धातवः उक्ताः,
तैः धातुभिः अस्माकम् अपेक्षितान् नूतनपदबन्धान् स्रष्टुं शक्यन्ते। प्रायः एतादृशः सुलभः उपायः इतरासु भाषासु नोपलभ्यते। पाणिनिना अस्माकं कोशवत् स्थापितः 200 धातवः। अत एव यः कोऽपि काव्यं रचयति, ये केऽपि काव्यं रचयन्ति, तादृशपदगुल्मैः युक्तं काव्यं रचयित्वा अस्मान् रञ्जयन्ति, रसिकान् रञ्जयन्ति। कुतः? तादृशपदबन्धः, विनियुक्तपदानामेव विनियोगः कर्तव्यः इति न्यूनतैव नास्ति। तादृशनूतनपदबन्धानां सृष्टिं कृत्वा विस्तरणम् अत्र भाषायाम् इतरभाषापेक्षया सुदृढम्। चतुर्थं, प्रायः इमम् अंशं साम्प्रदायिकाः अङ्गीकुर्युः मा वा कुर्युः। इतरभाषा पदानामपि अत्र समायोजनं सम्भवति। उदाहरणार्थं कार्यानं, बस् यानं, तत्र किञ्चित् हृदयमपेक्षते। तत्र कार् इत्यस्य नूतनं पदम् इति संस्कृतभाषायां निर्मातव्यम् इति आग्रहो नापेक्षते इति मम अभिप्रायः। कार्यानम् अतः तेलुगु इत्यादि भाषासु संस्कृतभाषातः पदानि अङ्गीकृत्य योजयन्ति। तद्वद् संस्कृतभाषायामपि यदा संस्कृतभाषातिरिक्तभाषा नास्ति तदा अन्या कथा। इदानीं तु अन्याः अत्यधिकाः भाषाः ताः विराजन्ते। तस्मिन् काले इतरभाषासु प्रसिद्धानि पदानि स्वीकृत्य अत्र वाक्यनिर्माणकरणे तथा दोषः न भाति इति सुहृदैर्विभावनीयम् इति। कार्यानं बस् यानम् इत्यादि रीत्या। अतः एतादृश पैरामीटर्स् चतुष्टयं यदस्ति तत् इतरासु भाषासु नास्ति इति अहं न वदामि। अत्र तु सुलभम् इतरभाषापेक्षया अत्यधिकं भाति इति अत्र विशेषो वर्तते। अत एव मया आरम्भे एकः श्लोकः उक्तः, स्वतः पदपदांशादि विभागालङ्कृतिमञ्जुलां नानाविज्ञाननिलयां वन्दे संस्कृतवाक्कलाम्। पश्यन्तु, शास्त्रेषु वा व्यवहारे वा अस्यां भाषायां पदानि, पदविभागाः अस्यां भाषायां यावत् संख्याकाः, पदविभागाः इत्यस्य मम अभिप्रायः पदप्रबन्धाः इत्यर्थः, पदविन्यासशक्तिः अस्यां भाषायां यथा दरीदृश्यन्ते इतरासु भाषासु तथा सुलभं नोपलभ्यते इति कृत्वा इयं या संस्कृतवाक्कला सा संस्कृतवाक्कला अस्माभिः अवश्यं सेवनीया। एवं स्थिते तादृशी संस्कृतभाषा यदा संस्कृतभाषा एव अस्मान् जीवयति, न तु संस्कृतभाषां वयं जीवयितुं प्रवृत्ताः इत्यमुम् अंशम् अहं जानामि। तादृशीं संस्कृतमातरम् अहं प्रार्थये स्वकीय प्रभावाविष्करणेन अस्मदीयान् बुद्धिविशेषान् विशदयतु इति। तादृश विज्ञान आकारभूते, विज्ञानस्य आकरे संस्कृतवाङ्मये इदम् अस्ति इदं नास्ति इति विवेक एव कर्तुं न शक्यते। सर्वे अंशाः अत्र निक्षिप्ताः सन्ति। इदं न प्रष्टव्यं, सर्वे अंशाः संस्कृतवाङ्मये सन्ति चेत् किमर्थम् इतरभाषायाः
प्रभावो वा इत्यादि चर्चा मद्दृष्ट्या न कर्तव्या इत्येव अहं चिन्तयामि। कुतः इत्युक्तौ तपसः एकः प्रभावः अस्ति। अस्माकं शास्त्रीयरीत्या आलोचनायां तपश्शब्दस्य आलोचनमर्थः। तप आलोचने इति पाणिनिमहर्षिरपि वदति। यः आलोचयति स एव तपः इत्युच्यते। मम कथनस्य अयम् अभिप्रायः, ये वैज्ञानिकाः अंशाः यद्यपि तैः वैज्ञानिकैः पाश्चात्यैः अथवा भारतीयैः वेदं दृष्ट्वा वेदं पठित्वा ज्ञाताः स्युः न ज्ञाताः स्युः, परन्तु आलोचनायां सत्यां बुद्ध्या यः आलोचयति तत्र असूयादि रागद्वेषादि दोषान् सर्वान् निराकृत्य स्वकीयया बुद्ध्या वास्तविकपरिशोधनेन यः कोऽपि पुरुषः विचारयति तत्र यः अंशः प्रतिफलितो भवति पर्यवसन्नश्च भवति सः अवश्यं वैदिकविज्ञानस्य समत्वमेव भजते। अर्थात् ते अंशाः वेदे विहित वेदे उक्त विज्ञान विषय तौल्यतामेव भजन्ते। अर्थात् कश्चित् योग्यः वैज्ञानिकः स्वकीयया बुद्ध्या आलोच्य विषयान् यदा व्यवस्थापयति स्वकीय रिसर्च मेथडालजी द्वारा यान् अंशान् उद्बोधयति जनान्, ते वैदिकविज्ञानस्य सुदूराः न भवन्ति। ते अंशाः अवश्यं वेदे कुत्रचित् निक्षिप्ताः भवेयुः। तान् विषयान् ते वेदं दृष्ट्वा वदन्ति इति न वदामि। वेदस्य माहात्म्यम् इदम् इति अनेन ज्ञायते यत् आलोच्य कश्चित् स्वजीवनं सर्वं तादृशविषये आलोचनां कृत्वा यः फलितं निष्कासयति तादृशाः एव अंशाः वेदे निक्षिप्ताः भवन्ति। अतः वेदः इति यः ग्रन्थः सः अस्माभिः केवलम् एकस्य वर्गस्य उपकारितया अथवा पूजा पुरस्कारादिषु उपयुज्यमानः कश्चन ग्रन्थविशेषः इति अस्माभिः नावधेयं। सः अवश्यं विज्ञानखनीभूतः वर्तते इति तत्र विश्वासः प्रथमं सम्पादनीयः। कुतः पश्यन्तु, तत्र वयम् इदानीं पर्यावरणविषये एव वयं किञ्चित् वेदोक्तपर्यावरणविषये किञ्चित् आलोचयामः। पर्यावरणशब्दे एव विशेषः। संस्कृतभाषायाः माहात्म्यं खलु। पर्यावरणं नाम किं? परितः सर्वतः आवरणम्, आच्छादनं, रक्षाकवचं। परितः पर्यावरणं केवलं वातावरणं न, परितः सर्वतः रक्षाकवचवत्। केवलं रक्षाकवचमेव न, अस्माकं पूर्वजानां बुद्धिः कियती सुदृढा आसीदित्यत्र एतादृशशब्दप्रयोगेनैव ज्ञायते। अहं वारं वारं वदामि, ये पूर्वजाः अस्माकं वसिष्ठ विश्वामित्रप्रभृतयः महर्षयः, ते साक्षात् स्वर्गादिकमेव स्वकीयया तपश्शक्त्या स्रष्टुं प्रभवन्ति। ते इदानीं मोबैल् इत्यस्य यत् टेक्नालजी अस्ति तद् निर्मातुं न प्रभवन्ति वा? यश्च पुरुषः लोकान्तरमेव स्रष्टुं समर्थः, स्वर्गो नास्ति, त्रिशङ्कुस्वर्गमेव निर्मितवान्, सः एतादृशं टेक्नालजी निर्मातुम् असमर्थो वा? ते सर्वे वैज्ञानिकाः सन्तोपि
अग्रे पुरुषाणां भावि पुरुषाणां क्लेशः कोऽपि न स्यात्। जनरेशन् इति यदुच्यते तत् स्थिरं भवेत्, मनुष्याणां परम्परा समीचीना भवेत् इति पर्यावरणस्य हितैषिणः सर्वे महर्षयः यत् स्रष्टव्यं तत् सृष्टवन्तः, यन्न स्रष्टव्यं सृजनसामर्थ्ये सत्यपि यन्न कर्तव्यं तन्न न कृतवन्तः इति अनेन अस्मदीय वैज्ञानिकग्रन्थेषु विषयाः निक्षिप्ताश्चेदपि अस्माकं पूर्वजैः वैज्ञानिकैः एतादृशे विपरीते कार्यक्रमे तेषां मतिर्नासीत्। कुतः? ते क्षणिक सुख प्रदायेषु विषयेषु ते रुचिन्न कुर्वन्ति। अवश्यं ये दीर्घं प्रयोजनकारी भवति, दीर्घकालम् अस्माकं पुत्र पौत्र एवं परम्परारीत्या सर्वेषाम् अग्रिम जनरेशन् इत्यस्यापि यथा उपयोगो भवेत् तादृशानेव कर्तुं ते उत्सहन्ते स्म। अतः अस्माकं पूर्वजैः यत् कृतं तद् साधु एव कृतम् इति प्रथमम् अस्माभिर्विश्वसितव्यम्। उदाहरणार्थम् अहम् एकं वदामि। प्रायः 5,000 वर्षेभ्यः प्राक् श्रीकृष्णस्य अवतारः आसीदिति अस्माकं सर्वेषां प्रसिद्धिरस्ति एव। अद्य वयं सर्वे किं कुर्मः? वयमपि तत्र अन्तर्भूताः एव खलु। यत् फैक्ट्री द्वारा कालुष्यं निर्गच्छति तत् नदीतटाकादिषु तत् कालुष्यं योजयित्वा नदीं वयं कलुषितां कुर्मः। भगवता कृष्णेन तु यमुनानद्यां सः विषसर्पः यः कालीयः, तं कालीयं कालीयवशात् यमुनानद्याः यत् कालुष्यं वर्धते स्म तत् कालुष्यं निवारयित्वा यमुनारक्षणं भगवता स्वयं कृतम्। अतः पर्यावरणविषये स्वयं भगवान् गोपान् प्रति वदति, प्रक्षीणतृणकाष्ठञ्च गोपैर्मथितपादपं घनीभूतानि यान्यासन् काननानि वनानि च तान्याकाशनिकाशानि दृश्यन्ते अयथा सुखं विक्रीयमाणैः काष्ठैश्च शाकैश्च वनसंभवैः उच्छिन्न सञ्चतृणैः घोषोऽयं नगरायते। तत्र मनसि तस्य कश्चन क्लेशोऽपि वर्तते इति भाति। भोः अयं घोषः, परन्तु घोषः नाम ग्रामः, अयं घोमः इदानीं नगरायते। किमर्थं? वस्तुतः कदाचित् इदं वनमासीत्। वने विद्यमानान् वृक्षान् भवन्तः नाशयित्वा तत्रत्यान् काष्ठान् सर्वान् विक्रीय तत्र महारण्यमासीत्, महारण्यं सर्वं निष्कास्य आकाश एव च वृक्षवशात् तत्र आकाश एव न दरीदृश्यते स्म, परन्तु आकाशं विमोकं च कृत्वा आकाशम् इदानीं सुस्पष्टं दृश्यते। तथा दृष्ट्वा जनानां सुखानुगुणम् अयं घोषः भवता नगरीकृतः, इदं समीचीनं वा इति भगवान् पृच्छति गोपान्। अतः तस्य ग्रामरक्षणे अत्यधिकश्रद्धा आसीत्। अस्माभिः यदा भागवतं रामायणादिकं पठ्यते तत्र कथा मुख्या नास्ति। कथा तु किञ्चित् तत्र जामितापरिहारार्थमेव। वस्तुतः तत्र एते अंशाः अस्माभिः कथं जीवनीयाः, वृक्षैः सह अस्माकं पर्यावरणेन सह अस्माकं कः सम्बन्धः, अस्माभिः कथं व्यवहर्तव्यः इत्येव अंशान् प्रथमतः व्यासादिप्रभृतयः उपदिशन्ति। तत्र भगवान् साक्षात् वदति, भवन्तः किमर्थम् एतं घोषं नगरीकुर्वन्ति इति पृच्छति। एवमेव
स्मृतिषु वृक्षच्छेदने सति दण्डनं विहितमस्ति। यथा पुण्यं पापम् इत्यत्र एतादृश राज्ञः दर्बार् मध्ये अयं दोषः क्रियते चेत् इदं दण्डनम् इतिवत् तस्य पेनाल्टी इत्युच्यते इंग्लिश भाषायां। तत् पेनाल्टी वृक्षच्छेदने एतावन्तः वृक्षाः अनेन छिन्नाः इति ज्ञातं चेत् तस्य एतावत् मूल्यं दातव्यम् इति याज्ञवल्क्यस्मृतौ वर्तते। अनेन अस्माभिः अस्माकं पूर्वजैः पर्यावरणविषये कियती श्रद्धा दत्ता इति ज्ञायते। एवं कृष्णस्य व्यवहारोऽपि अनेन अवगम्यते। एवं तैत्तिरीय ब्राह्मणे अरण्यान्यरण्यान्यसौ या प्रे वनश्यसि कथाग्रामन्न पृच्छसि न त्वाभीरिव विन्दति आञ्जनगन्धिसुरभिं वन्नाम् अकृषीवलां प्राहं मृगाणां मातरम् अरण्यानीमशगुंसिषम्। इदं ब्राह्मणेऽपि वर्तते, किञ्चित् ऋग्वेदेऽपि वर्तते, यजुर्वेदेऽपि वर्तते। तत्र महर्षयः तत्र वेदमाता एव साक्षात् अरण्यं देवतां कृत्वा, अरण्य नाम अरण्याधिष्ठातृदेवताः भवन्ति, ताम् अरण्याधिष्ठातृदेवतां प्रार्थयते एवं, हे अरण्यदेवता, हे अरण्यदेवते, अहं पश्यन्नेव आसं अहं यदा पश्यन्नेव आसं मम चक्षुषः सन्निधाने एव भवती अन्तर्धानं प्राप्नोति। नाम मम चक्षुषः मम जीवनकाले एव अहं मम बाल्यकाले अत्र अरण्यम् अपश्यम्, इदानीम् अत्र अरण्यं न दृश्यते। तत्र वेदेन अत्यन्तम् एकः रमणीयः विषयः उक्तः। यदा ग्रामाः नगराश्च सुभिक्षाः भवेयुः, कथं सुभिक्षाः भवेयुः इत्युक्तौ यदा अरण्यं समीचीनं भवति। वयं बुद्धिमान्द्यात्, अत्र एतादृशपदप्रयोगे सङ्कोचोऽपि न कर्तव्यः, वनस्य विस्तारः, नगरस्य विस्तारः, ग्रामस्य विस्तारः इत्यभिप्रायेण अरण्यस्य नाशं कुर्मः। श्रुतिस्तु वदति भोः यदा ग्रामस्य विस्तारः कर्तव्यः, यदा नगरस्य विस्तारः कर्तव्यः, अवश्यम् अरण्यरक्षणं कर्तव्यम्। कुतः? अरण्ये रक्षिते एव भवदीयकन्दमूलादीनाम् उत्पत्तिः इतोपि रमणीयतया भवति। ग्रामे यथा अरण्ये तथा ग्रामे कर्तुं न शक्यते। किञ्च अकृषीवलाम्, अत्र तु कृषीवलेन केनचित् कर्तव्यं, ग्रामे नगरे वा। अरण्ये कः कृषीवलः वर्तते? भगवान् एव तत्र कृषीवलः। कृषिकः कोऽपि नास्ति। अरण्यान्यरण्यान्यसौ या प्रे वनश्यसि कथाग्रामन्न पृच्छसि न त्वाभीरिव विन्दति। किञ्च अरण्ये सति ग्रामः, अरण्ये सति नगरम् इति श्रुतिः वदति। इदानीम् अरण्यमेव अरण्यं गच्छति। सामान्यतः लोके व्यवहारो वर्तते, अरण्यं गतः इत्युक्तौ तेन सह कार्यं नास्ति इत्यर्थः। यदा अरण्यमेव निर्जरारण्ये, अरण्यं गतः इत्यस्य निर्जनप्रदेशे गतः इत्यर्थः खलु। अरण्ये अस्ति, अत्र लोके नास्ति इत्युक्तौ निर्जनप्रदेशे वर्तते। अरण्यमेव निर्जनं, नाम अरण्यं स्वकीयं कार्यं त्यक्त्वा अन्यदेव करिष्यति। तर्हि ग्रामस्य स्थितिः नगरस्य स्थितिर्नास्ति इति वदति। कुतः? कन्दमूलादि फलानि वा विपुलः आहारविशेषो वा अरण्ये यथा उपलभ्यते तथा इतरत्र नोपलभ्यते। ग्रामस्य रक्षणं, नगरस्य रक्षणं अरण्यरक्षणद्वारा कर्तव्यम् इति अयं मन्त्रः उपदिशति। अरण्यान्यरण्यान्यसौ इत्यादि मन्त्रः। अतः श्रुतिः अत्र अस्माकं वैज्ञानिकग्रन्थेषु एतादृशाः केवलं
अत्र केवलं मततत्त्वविचाराः सन्ति इति ये चिन्तयन्ति तान् प्रति एते अंशाः अवश्यं दर्शनीयाः भवन्ति। अन्यत्रापि श्रुतिः एवं वदति, अस्माभिः द्यौः पिता पृथिवी माता सोमो भ्राता दितिः स्वसा इति। अस्माकं परितः यद्वर्तते तत् स्वबान्धवान् इति चिन्तया इति श्रुतिः उपदिशति। नाम अस्माभिः इतरेषाम् अपकारः क्रियते, स्वबन्धुषु अथवा स्वपरिवारजनेषु तु अपकारः कर्तुं नोत्सहते। तदर्थं केवलं स्वपुत्र एव पुत्रः न, द्यौः पिता, स्वर्गः यः उपरि अन्तरिक्षं यद्वर्तते सः पिता, पृथिवी माता, मातुः अपकारं पितुः अपकारं करोषि न कर्तव्यं, पर्यावरणरक्षणं कर्तव्यम् इति वदति। अस्माकम् अभियुक्तिरपि एवं प्रसिद्धा वर्तते, परोपकाराय वहन्ति नद्यः, परोपकाराय फलन्ति वृक्षाः, परोपकाराय दुहन्ति गावः, परोपकारार्थमिदं शरीरम्। वृक्षः तत्र नदी स्वकीयं किं फलम् अभिप्रेत्य तद् नदी सर्वदा प्रवहति, तस्य कोऽपि प्रयोजनं न किमपि प्रयोजनं न दृश्यते। तथापि केवलं परोपकारः, जनानां या आर्द्रता तृष्णा वर्तते तां तृष्णां व्यावर्तयितुमेव नद्यः प्रवहन्ति। एवं परोपकाराय वृक्षाश्च तादृशमेव तदर्थमेव फलन्ति। परोपकाराय दुहन्ति गावः, परोपकारार्थमिदं शरीरम् इति। अतः परोपकारम् इति अत्यन्तं मुख्यः अंशः। यमुनानदी मध्ये मया पूर्वोक्तरीत्या कृष्णः यमुनानदीतीरे गोपान् उद्दिश्य एवं वदति, पश्यैतान् महाभागान् परार्थैकान्तजीवितान् वातवर्षतपहिमान् सहन्तो वारयन्ति नः। अहो येषां वरं जन्म सर्वप्राण्युपजीवनं सुजनस्यैव येषां वै विमुखा यान्ति नार्थिनः। पत्रपुष्पफलच्छाया मूलवल्कलदारुभिः गन्धनिर्यासभस्मास्थितोक्तैः कामान् वितन्वते। बृन्दावने ये वृक्षाः सन्ति तान् वृक्षान् पश्यन्तु। एते वृक्षाः स्वार्थं न जीवन्ति, अपि तु स्वजीवनं सर्वं परोपकारार्थमेव व्यापयन्ति। वायुं वर्षपातम् एवं हिमं सर्वं वातवर्षतपहिमान् आतपं हिमं सर्वं सहन्तः ये स्वकीयं सर्वं जीवनं यापयन्ति। केवलं यापयन्ति न, इतरान् उपकरन्ति च। स्वयं क्लेशम् अनुभवन्तः इतरान् अस्मान् उपकुर्वन्ति, अस्माकं छायां दास्यन्ति, अस्मान् प्रति छायां दास्यन्ति। दातः कश्चित् दानस्वभावी पुरुषः याचकानां यथा ददाति तथा वयम् अस्माभिः अपृष्टाः एव वृक्षाः अस्माकम् अपेक्षितान् सर्वान् अंशान् पूरयन्ति। अतः तेषां वृक्षाणां विषये अस्माकम् अवश्यं जागरूकतया भाव्यम् इति अत्यन्तं श्रद्धा वृक्षेषु अपेक्षते इति भगवान् गोपान् प्रति उपदिशति। इदं सर्वं किमर्थम् उपदिशति? धर्मज्ञः भगवान् कृष्णपरमात्मा इत्युक्तौ तत्र स्मृतिषु एवं निगदितं वर्तते, यस्य पुत्रसन्ततिर्नास्ति अथवा सन्ततिर्नास्ति तेन वृक्षाः यस्य पुत्रसन्ततिरस्ति तेन न कर्तव्यं न,
यस्य सन्ततिर्वर्तते यस्य सन्ततिर्नास्ति उभाभ्यामपि गृहे वृक्षाः पुत्रवत् पालनीयाः इति शास्त्रम् उपदिशति। पुत्रे मृते पुत्रे उत्पन्ने यादृशः उत्सवः कर्तव्यः तादृशः एव उत्सवः वृक्षे आरोपिते वृक्षे वर्धिते सर्वं कर्तव्यम् इति शास्त्रम् उपदिशति। एवमेव येषां पुत्रसन्ततिर्वर्तते पुत्रसन्ततौ एवं विशेषं वदन्ति ते श्राद्धादिकर्म सम्यक् कुर्वन्ति इति। तत्र पुराणम् एवं वदति उत्तरपर्वे पुत्राः संवत्सरस्यान्ते श्राद्धं कुर्वन्ति वा न वा प्रत्यहं पादपाः पुष्टिं श्रेयोर्थं जनयन्ति। पुत्राः वत्सरे एकवारम् आब्दिकं कर्म कुर्युः मा वा कुर्युः, परन्तु यः मृतः पिता स चेत् वृक्षारोपणं कृत्वा मरिष्यति अथवा मृतो भवति, ते वृक्षाः तस्य श्रेयार्थं प्रयासं कुर्वन्ति। तस्य श्रेयः यथा मृतस्य यथा श्रेयः जायते तदर्थं ते प्रयासरताः भवन्ति। प्रत्यहं पादपाः पुष्टिं श्रेयोर्थं जनयन्ति। पुत्रो नास्ति चेत् सद्गतिर्नास्ति इति अथवा एवं वदन्ति। तत्रापि एकः श्लोकः वर्तते, पुत्रैर्विना शुभगतिर्न भवेन्नराणां दुष्पुत्रकैरिति तथोभयलोकनाशः एतद्विचार्य सुधिया परिपाल्य वृक्षान् पुत्राः पुराणविधिना परिपालनीयाः। पुत्राः न सन्ति चेत् मानवानां शुभगतिर्नास्ति, अत्र तथा दोषो नास्ति। कदाचित् पुत्रः उत्पन्नः, सः अत्यन्तं दुष्टः तद्वशात् अस्मिन् लोके परलोके च सुखं नास्ति। कुतः? अस्मिन् लोके मातापित्रोः तथा क्लेशं जनयति, मरणोत्तरं श्राद्धादिकं न करोति, तेन पुत्रेण सतापि उपयोगो नास्ति। अतः पुत्रेण भाव्यं, परन्तु तेन सत्पुत्रेण भाव्यं। परन्तु सत्पुत्रः दुष्टपुत्रः इति अस्माभिः कथं निश्चेतुं शक्यते? तद् भाग्याधीनं भवति। अतः पुत्रैर्विना शुभगतिर्न भवेन्नराणाम् इदं समीचीनं, परन्तु दुष्पुत्रकैरिति तथोभयलोकनाशः। अतः पुत्रः उत्पद्यते चेत् सः समीचीनो भवति, मां तारयिष्यति इति का कथा? अतः तत्र कः उपायः? एतद्विचार्य सुधिया परिपाल्य वृक्षान् पुत्राः पुराणविधिना परिपालनीयाः। अतः पंडिताः, अस्माकं पूर्वजाः पंडिताः इदं सर्वं समीचीनतया आलोच्य वृक्षान् आरोप्य पुराणविधिना प्राचीनैः स्वकीयैः प्राचीनैः वृक्षाः यथा रक्षिताः कालानुसारेण तस्य रक्षणं कृत्वा ये वृक्षान् परिपालयन्ति तेषां सत्पुत्रे सति यादृशः उपयोगः यादृशं फलं लभ्यते तादृशं फलं ये वृक्षान् रक्षयन्ति तेषामपि लभ्यते इति अत्र अनेन श्लोकेन अस्माकं ज्ञायते। अपुत्रया पुरापूर्वा पार्वत्या मन्दराचले अशोकशोकनाशनः पुत्रत्वे परिकल्पितः। एवं बहुत्र पुराणेषु एवं दृश्यते। किं पार्वती देवी स्वकीय अपत्यभाववशात् क्लिन्ना आसीत्। तदा महेश्वरस्य उपदेशवशात् सा पार्वती देवी अपुत्रया पुरा अपूर्वा पार्वत्या मन्दराचले अशोकशोकनाशनः पुत्रत्वे परिकल्पितः। एकः अशोकवृक्षः आसीत्। अशोकवृक्षमेव स्वपुत्रम् इति भावयित्वा अधिकं कालं यापितवती इति इदं श्लोकं वदति। अतः अस्माकं
पूर्वजैः प्राचीनैः सर्वैः कथं पर्यावरणविषये श्रद्धा दत्ता इति अस्माभिः। एवमेव अतीतानागतान् सर्वान् पितृवंशांस्तु तारयेत् कान्तारे वृक्षारोपी यस्तस्माद् वृक्षांस्तु रोपयेत् तत्र पुत्रा भवन्त्येते पादपा नात्र संशयः परं लोकं गतस्सोऽपि लोकानाप्नोति चाक्षयान्। पुष्पैः सुरगणान् सर्वान् फलैश्चापि तथा पितॄन् छायया अतिथीन् सर्वान् पूजयन्ति महीरुहाः। अयमपि श्लोकः अत्यन्तं रमणीयः, अस्माकं मनसि ध्येयः। किं वदन्ति, ये अरण्ये वृक्षारोपणं कुर्वन्ति, ग्रामे नगरे कुर्वन्ति चेत् कैमुतिकन्यायेन, यः कश्चित् पुरुषः अरण्ये कान्तारे वृक्षारोपी सः पूर्वोक्तरीत्या कान्तारः नाम अरण्यं सुभिक्षं भवति चेदेव ग्रामः एवं नगरश्च सुभिक्षो भवति इति कृत्वा कान्तारे यः वृक्षारोपी सः किं करोति इत्युक्तौ केवलं अस्मत् स्वकीयप्रयोजनमेव न पश्यति, येषां स्वपूर्वजेषु श्रद्धा वर्तते पितृवंशानपि सः तारयति। कथं? तत्र यदा वृक्षाः आरोपिताः भवन्ति, यदा ते वृक्षाः पुष्पिताः भवन्ति तदा पुष्पैः सुरगणान् प्रीणयति, फलैः पितृगणान् प्रीणयति, तदीयछायया अतिथीन् प्रीणयति। पश्यन्तु, अतिथिदेवो भव, मातृदेवो भव, पितृदेवो भव, आचार्यदेवो भव, अतिथिदेवो भव। इदमेव खलु वेदेन उपदिष्टम्। एकस्य वृक्षस्य आरोपणेन सचेद् वृक्षः पुष्पितो भवति, तैः पुष्पैः देवपूजनं भवति, तेन देवाः प्रीणन्ति, फलैः पितरश्च प्रीणन्ति, छायया अतिथयः प्रीणन्ति इति सर्वोऽपि वेदार्थः एकस्य वृक्षस्य समीचीनस्य आरोपणेन लभ्यते, महत्पुण्यं लभ्यते इति अत्र अस्मिन् पुराणे, कस्मिन् पुराणे इति नैव शङ्कनीयं, तत्रत्य एते सर्वे श्लोकाः प्रायः मया भारतग्रन्थादेव मया स्वीकृताः। ते महाभारते एते सर्वे तत्तत् पर्वणि एते उपलभ्यन्ते। केवलं पुराणेषु वेदेष्वेव न, अस्माकं काव्येष्वपि पर्यावरणविषये वृक्षारोपणविषये अधिकां श्रद्धां दर्शयन्ति इति भाति। मया वृक्षः इति उपलक्षणतया उच्यते। वृक्षारोपणे यथा श्रद्धा तथा नदीरक्षणेपि अतएव इष्टापूर्तम् इति अस्माकं व्यवहारः। इष्टापूर्तम् इति, इष्टं नाम तत्र मार्गद्वयं, श्रुतिः सम्यक् वदति। इष्टं नाम यथा वेदेन विहितं ज्योतिष्टोमः, सोमयागः इत्यादि यागकरणं, तदर्थं तु एका प्रक्रिया। पूर्तं तेन इष्टं यः करोति, नाम वेदविहितकर्मानुष्ठानं करोति यः, तस्य स्वर्गं फलं लभ्यते। द्वितीयं पूर्तम् इति। पूर्तं नाम किं? यस्य नगरे कूपनिर्माणं, यत्र जलं नास्ति, जलस्य संक्षयः, नाम ड्याम् इत्यादिकं यदुच्यते, तादृशनिर्माणे यस्य श्रद्धा भवति तस्यापि स्वर्गः लभ्यते इति इष्टापूर्ते इति उच्यते। पूर्तं नाम तत्र नगरेषु अपेक्षितजलादिव्यवस्थाकरणं, तत्र नगरे वा ग्रामे वा ये जनाः सन्ति तेषां जनानां आवासयोग्यं, तत्र जीवनाधारभूतं जलं, वृक्षः, एवं पर्यावरणरक्षणम् इत्यादिकं यैः यद्यत् कर्तव्यं तत्सर्वं पूर्ते आगच्छति। तद् वैदिककर्मसमं, तदवश्यं कर्तव्यमित्येव शास्त्रम् उपदिशति। रघुवंशे देवदारुवृक्षं स्वीकृत्य शिवः स्वकीयं पुत्रम् इति चिन्तयति।
एकः श्लोकः वर्तते अमुं पुरः पश्यसि देवदारुं पुत्रीकृतोऽसौ वृषभध्वजेन यो हेमकुम्भस्तन निःसृतानां स्कन्दस्य मातुः पयसां रसज्ञः इति पार्वती देवी एवं शिवम् उद्दिश्य एवं वदति। शिवस्य विषये अन्यान् प्रति उपदिशति। अमुं पुरः पश्यसि देवदारुं पुरतः यः देवदारुवृक्षः वर्तते वृषभध्वजेन मम भर्त्रा पुत्रीकृतः अयं कुतः यो हेमकुम्भस्तन निःसृतानां स्कन्दस्य मातुः पयसां रसज्ञः मम पार्वत्याः हेमकुम्भस्तन पयोरसः यः वर्तते स्तनान् निर्गतः यः पयोरसः सः तद् जानाति इत्यपि वदति। नाम परमेश्वरस्य एवं रीतिं दर्शयन्ति। भो पुत्रवृक्षा केवलं वृक्षाः नाम सामान्याः न सन्ति, ते पुत्रवत् परिपालनीयाः इति। एवं अभिज्ञानशाकुन्तल नाटके अपि इदं अस्माकं प्रसिद्धमेव वनज्योत्स्ना इति तस्य प्रसिद्धिर्वर्तते। वनज्योत्स्ना इति लतां स्वीकृत्य सा दुष्यन्तस्य गृहस्य गमनसमये शकुन्तला वनज्योत्स्ना नाम्नीं लताम् आलिङ्ग्य एवं प्रीत्या आलिङ्ग्य भाषते। शकुन्तला लताभिः सह भाषते इति अभिज्ञानशाकुन्तले वर्तते। नाम स्वजीवनम् इदानीम् अहं तत्र उदाहरणं एवं वक्तुम् इच्छामि। अद्यत्वे मोबैल् इत्यनेन अस्माकं यदादृशः अनुबन्धः वर्तते, पूर्वजैः प्रायः वृक्षैः स्वकीयपरितः विद्यमान नदादिभिः सह तादृश पर्वत नदी नदा वृक्षादिविषये तेषां तादृशी श्रद्धा अस्ति इति भाति। एवं मेघसन्देशस्तु अस्माकं प्रसिद्ध एव। तत्रापि एतादृशमेव अंशं स्वीकृत्य पण्डितराजेन कालिदासेन सम्यक् निरूपितं वर्तते। अस्माकं काव्यनिर्माणे एते नियमाश्च तैः स्थापिताः। यदा एकस्य काव्यस्य निर्माणं भवेत् तत्र अवश्यं नदीनदानां वर्णनं वृक्षाणां वर्णनम् अवश्यं कर्तव्यम् इति नियमः कृतः। केवलं काव्यनिर्माणं नाम यत्किञ्चित् तत्र कथामुक्त्वा निर्गमनं न, तत्र सन्दर्भानुसारं पर्यावरणस्य एवं नदी नद पर्वतादीनां वर्णनं समीचीनतया कर्तव्यमिति निर्बन्धः स्थापितः। अनेन ज्ञायते अस्माकं पूर्वजैः कथं पर्यावरणविषये श्रद्धावहैः भूतमिति। अनेन अतः यद्यपि अद्यत्वे टेक्नालजी इत्यस्य उपयोगं वयं सर्वे कुर्मः, तस्य विपरीतप्रभावं जानतः अपि वयं विनियोगं कुर्मः इति विशेषः। तत्र नाहम् अतिरिच्ये न भवन्तः, तथापि यथासम्भवं ततः न्यूनीकरणार्थं प्रयासं कृत्वा अथवा तत् भावी जनरेशन् कृते अस्माभिः यद्यत् कर्तव्यं तत् कर्तुम् अस्माकम् उत्साहो भवेदिति मम मनीषा वर्तते। कुतः एका विचारधारा वर्तते। सर्वे अद्य योग्याः सर्वे बहवः एवं वदन्ति, अस्माकं पूर्वजैः एवं कृतम् इति वयं गर्वेण वक्तुं प्रभवामः। प्रायः अग्रिमे काले एतादृशं वाक्यं श्रोतुं प्रायः अवसरो न लभ्येत इति भाति। तदा अग्रिमाः जनाः पुत्रपौत्रादयः एवं निन्दयेयुः, अस्माकं पूर्वजैः सर्वं नाशितं, अतः अस्माभिः किं कर्तुं शक्यते इति न ब्रूयुः। यथा वयम् अस्मदीयपूर्वजान् यथा गौरवेण पश्यामः, तथा अस्माकम् अनन्तरभाविनः जनाः अपि अस्मान् गौरवेण पश्येयुः इत्येतदर्थम् अस्माभिरपि पर्यावरणविषये अवश्यम् आलोचनीयम्। एवं वेदः केवलम् एकः ग्रन्थः कस्यचित् वर्गस्य सम्बन्धी इति न चिन्तनीयं।
तत्र वैज्ञानिकाः एव अंशाः वर्तन्ते इत्यत्र निर्विवादं वर्तते। तत्र वैज्ञानिकेष्वेव अंशेषु पर्यावरणमपि आगच्छति। कथं विशेषः कः, कथं वैज्ञानिकम् इत्युक्तौ पर्यावरणस्य वैज्ञानिकस्य कः सम्बन्धः इति मा प्रष्टव्यं। कथं वृक्षारोपणं कर्तव्यं, कदा जलं दातव्यं, कस्मिन् ग्रीष्मकाले कदा जलं दातव्यं, शीतकाले कदा जलं दातव्यं, वर्षकाले कदा जलं दातव्यम् इत्यादि व्यवस्थाः अपि वेदे दरीदृश्यन्ते। केवलं कस्मिन् समये कुत्र कीदृशस्य वृक्षस्य आरोपणं कर्तव्यं, छेदने सत्यपि छेदनार्थं किं कर्तव्यं, यदा व्यवस्थार्थं तु कदाचित् छेदनमपि अपेक्षते। छेदनार्थमपि यदा पुत्रवद् वयं वृक्षं परिपालयामः, वृक्षपुत्रस्य छेदने कदाचित् तादृशी स्थितिरायाति, पुत्रस्य छेदनं, तदर्थं किं कर्तव्यम् इत्यपि व्यवस्थां करोति श्रुतिः। अतः केवलम् अस्माकं वेदनामात्रं न, भावि जनरेशन् कृते यद्यदपेक्षते, यथा मनुजेन आलोचनीयं तत्सर्वं यथा आलोचनीयं तदपि अस्मान् प्रति वेदः उपदिशति इति कृत्वा वेदे अस्माकं विश्वासः अपेक्षते। वेदे सर्वे वैज्ञानिकाः अंशाः अवश्यं लभ्यन्ते। अत्र मया केवलं एकः अंशः केवलम् अत्र निरूपितः, अनेके अंशाः, कोटिशः अंशाः अत्र निरूपयितुं शक्यन्ते। यथा अत्र समयानुसारेण पर्यावरणविषये मया अत्र किञ्चित् उपपादितम्। अत्र ये गुणाः सन्ति तान् गुणान् पण्डिताः स्वीकुर्वन्तु, ये दोषाः सन्ति तान् दोषान् मम उपरि त्यक्त्वा तान् दोषान् मह्यं सूचयन्तु इति सविनयं प्रार्थये। एतादृशम् अवकाशं दत्तवद्भ्यः निर्वाहकेभ्यः पुनः मदीय कार्तज्ञपारम्पर्येण भृत्वा अहं मदीय वाग्व्यापाराद् विरमामि। नमस्कारः। अन्ते कूपटिनो संस्कृतकेन्द्रस्य कार्यकर्त्रीं नन्दिनी भगिनीं धन्यवादसमर्पणार्थम् आह्वयामि। नमो नमः। सम्भाषणतः शास्त्रपर्यन्तम् इति संस्कृतभारत्याः ध्येयः अस्ति। संस्कृतपठनेन अनेकविषयज्ञानं प्राप्य वयं लाभान्विताः भवामः इति जानीमः एव। तस्य निदर्शनम् अद्य दृष्टवन्तः। पर्यावरणसंरक्षणं सम्प्रति अतिमुख्यः विषयः वर्तते। सनातनवाङ्मये तस्य उल्लेखं सम्यक् परिचायितवान् अद्य अध्यापकः श्रीमान् डॉक्टर् बिल्वेशशर्मा महोदयः। सः समयं स्वीकृत्य उत्तमरीत्या अस्मान् बोधितवान् इति मोदकरः विषयः। एतेन वयं सर्वे अपि प्रेरणां प्राप्य इतोपि पठनम् अनुवर्तयितुं प्रयतामहे। महोदयाय अस्माकं सर्वेषां पक्षतः कार्तज्ञं निवेदयामि। सर्वेभ्यः दर्शकेभ्यः च धन्यवादान् समर्पयामि। एतस्मिन् कार्यक्रमे भागम् ऊढवद्भ्यः कार्यकर्तृभ्यः च धन्यवादान् समर्पयामि। अधुना शान्तिमन्त्रेण एतं कार्यक्रमं समापयामि। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः।